नमो भगवते वासुदेवाय ॐ श्रीकृष्ण परमात्मने नमः तदनु नन्द नृपपुरीं करदान हृदयगदं समवलोक्य जगादकवल्पिता विदिदकं ससहाय जनोद्यमा अयि सहे तव बालक जन्म मां सुखयदेत्य जन्मवल जा इति भवल्पितृतं व्रजनाय समधिरोप्य शशंसमादरान् इह जन्ध्यनिमित्तशतानि दे कटगशीलिततो लघु गम्यदाम् इति च तत् वजसा व्रजनाय वो पवदवाय भिया धृतमाययौ अवसरे खलु तत्र च काचन प्रजपदे मधुरागतिरङ्गन तरलषट्पदलालितकुन्दला कपटपोतक ते निकटं गदा सपदि सा कृतबालकचेदना निधिचरान्वयजा पूदना व्रजवधूषिभेयमिशतीषु भवन्दमुपाददे ललितभावविलासकृदात्मभिन् युवतिभि प्रतिरोद्धुमपारिता स्तनमसौ भवनान्दनिषे दुषी प्रददुषी भवदे कपडात्मने समधिरुह्यतदङ्गमशङ्गिता त्वमधबालकलोपनरोषिध महदि वाम्रफलं कुचमण्डलम् दुर्बिषदूषितं असुभिरेव समन्धयदितनमसौस्तनिस्वन निरपदिनिजं बभु प्रतिगदासार्य भुजौ उभौ भयदघोषण भीषण विग्रह श्रवणदर्शन मोहितवल्लवे प्रजपदे तदुरस्थलखेलुन्दृणद ना गोपुवनमङ्गल नामभिरेव युवति बहुधाकृतरक्षणा त्वमयिवाद निकेदन